रोदन्वत्प्रदेशे शशिमणिविलसत्सैकते मोक्तिकानां माला क्लुप्तासनस्तस्फटिकमणिनिभैर्मोक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैर्परिविरचिते मोक्तपीयूषवर्षे आनन्देन पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्व्यदा सुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोर्ध्योर्मुखमपि दानो यस्य वास्तेयमध्ये अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्ये चिन्त्रं रम्यविदेतं त्रिगुणवपुषं विष्णुमेशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वागारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वंदे विष्णुं भवभैरवं सर्वभूतैकनाथं शङ्खचक्रं सकरेतकुण्डलं सवेतवस्त्रं सरसेरुरक्षणं सहारवक्षस्थलशोभिकौस्तुभं नम विष्णुं सरसा चतुर्भुजां छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदस्याममायताक्षालङ्कृतां चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गतवक्षसां रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरि ओम्।